नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। सर्वतः पाणिपादं तत्सर्वतोक्षिशिरोमुखम्। सर्वतो अग्रे किम् आगच्छति? विस्मृतवान् एतत् श्लोकम्। सर्वतः पाणिपादं तत्सर्वतोक्षिशिरोमुखम् सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। तर्हि तस्तादृश विष्णोः दिव्यसहस्रनामस्तोत्रस्य तत्र त्रयोविंशतितमः श्लोकः 23 श्लोकसङ्ख्या। सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः। गतदिने शर्मा इति नाम्नः उपरि चर्चितं, शरणम् इति नाम्नः उपरि अपि चर्चितं। शरणं शरणम् इत्युक्ते आर्तानाम् आर्तिहरणत्वात् शरणम् इति। शर्म इत्युक्ते आनन्दस्वरूपत्वात् शर्म इति। परमानन्दरूपत्वात् शर्म। तर्हि तत्रैव शर्मा इति शब्दः कुत्र कुत्र प्रयुक्तः अस्ति इत्यपि दृष्टमासीत्। किञ्चित् इतोपि शृ धातुः अस्ति, शृणाति दुःखं सर्वविधं दुःखम् इति शर्मा इति दृष्टमासीत्। पुनः अन्यत् अग्रे पश्यामः, किमपि अवशिष्टमस्ति चेत् पश्यामः। शर्मन् इति शब्दः। अस्तु, पुनः विश्वस्य कारणत्वात् विश्वरेताः इति यत्र अस्ति। शर्मन् इति विषये अन्यत् किमपि अस्ति। शर्मादेवश्च विप्रस्य एतत् सर्वं दृष्टमासीत्। अ ब्लेस्सिङ्ग् इत्यपि अस्ति अर्थः। प्लेजर् हैप्पिनेस् इत्यपि अर्थः अस्ति। पुनः प्रोटेक्शन् इत्यपि किमपि अस्ति। अ हौस् शर्मन् इति विषये एवं बहुविध अर्थाः सन्ति। पार्टिक् फार्मुलास् identified with Sharva and with watch happy इति एतावत् सर्वं दृष्टं शर्मा इति विषये। तर्हि विश्वरेताः इति 88तमः नामः, 88th नेम् विश्वरेताः। रेताः इति शब्दस्य कः अर्थः? रेतस् इति वा? विश्वरेताः अत्र किमस्ति? विश्वस्य कारणत्वात् विश्वरेताः इति अस्ति। किमपि वदति वा? न न सत्यं रेतस् इति सत्यं। विश्वरेताः, विश्वरेतसौ, विश्वरेतसः इति शब्दः प्रचलति वा? रेताः, रेतसौ, रेतसः इति प्रायशः। यथा चन्द्रमाः, चन्द्रमसौ, तादृशं शब्दः अस्ति, भवति वा? भवति। अस्तु, रेतः ह्रीयते, क्षरतीति रेतः, क्षरतीति रेतः, ह्रीयते इति अत्र अस्ति। कः अर्थः न जानामि। सुरीभ्यां तुट् इति अस्मिन् तस्य तुट् शुक्रम् इति अस्ति। शुक्रम् इति तत्र यथा सन्तानोत्पत्तिकारणं तत्र द्रव्यम् इत्यपि अस्ति। पुनः सप्तधातुः अस्ति खलु, शरीरे सप्तधातवः भवन्ति, तन्मध्ये एकं शुक्रम् इति अत्र अस्ति, रेतः। यथा स्त्रीणां रजोमयं रेतो बीजाढ्य बीजाढ्यम इंद्रियम नरे, मनुष्यों में तत्र किमपि बीजाढ्यम, तत्र किमपि इंद्रियम, तत्र किमपि भवति इति। तस्मात् संयोगतः पुत्रो जायते गर्भसंभवः। प्रथमे अहनि
रेतश्च संयोगात् कलनञ्च यत् इति हारीते शरीरस्थाने प्रथमे अध्याये मातापित्रोः बीजदोषात् अशुभैश्चावृता अशुभैश्च आवृतात्मनः गर्भस्थस्य यदा दोषाः प्राप्य रेतो वहाः शिराः इति किमपि अस्ति तत्र विज्ञानम् उच्यमानमस्ति कुत्र कुत्र अस्ति इति द्रष्टव्यम् एतत् सर्वं शोषयन्त्याशु तन्नाशाद् रेतश्चाप्युपहर् उपहर्ण्यते तत्र संपूर्ण सर्वांगः स भवत्यपुमान् पुमान् अपुमान् पुमान् भवति इत्युक्ते कथम् एकस्य जन्म भवति इत्येतत् तत्र उच्यमानमस्ति मातापित्रोर्बीजदोषाद् आशु आशु अशुभ अशुभैः च आवृतात्मनः गर्भस्तस्य यदा दोषाः प्राप्य रेतो वहा शिराः शोषयन्त्याशु तन्नाशाद्रेतश्चाप्युपहर्ण्य उप उपर्हन्यते तत्र संपूर्ण सर्वांगः स भवत्यपुमान् पुमान् एते त्वसाध्या व्याख्याताः तन्निपात समुच्छ्रयात् इति चरके चिकित्सास्थाने चरकसंहितायाम् अस्ति इति तत्र अत्र दत्तम् अप्सुरेतः निषेधो यथा अप्सुरेतः पातनिषेधो यथा ओहो अप्सु पानी में रेत को नहीं गिराना चाहिए एवं किमपि अस्ति न वाम न वामहस्तेनोद्धृत्य न वामहस्तेनोद्धृत्य वामहस्तेन उद्धृत्य पिबेद्वक्त्रेण वा जलम् ओ वक्त्रेण वक्त्रेण इत्युक्ते वक्त्रशब्दस्य कः अर्थः श्रूयते वा वक्त्र वक्त्र इति मुखं वा सत्यं वामहस्त आ? आ, इत्युक्ते वामहस्तेन उद्युत्य पानी नहीं पीना चाहिए एवं किमपि अस्ति प्रायशः वक्त्रेण न पिबे वा जलं नोत्तरे दनुपस्पृश्य नोत्तरे न उत्तरेद न उत्तरेत अनुपस्पृश्य नाप्सु रेतः समुत्सृजेत अप्सु पानियों में रेत को नहीं छोड़ना चाहिए एवं अस्ति अत्र किं किं कारणमस्ति अथवा किमर्थम् एवं सर्वं वदन्ति पुनः एतस्य सर्वस्य कथितस्य वचनस्य अप्लिकेशन् कथं कथं भवति कुत्र कुत्र भवति इत्यादि सम्यक् रूपेण ज्ञानेन भवेत् अहं तु तथा तत्र विज्ञानं सम्यक् रूपेण न जानामि अत्र विद्यमानम् अतः केवलम् उपरिष्टात् वयं स्वीकुर्मः अत्र एवं लिखितमस्ति इति तत्र यत्किमपि उत्तम इत्युक्ते सर्वम् उत्तमं भवति किन्तु यथा वैद्यालये औषधानि भवन्ति वयं केवलं पश्यामः तत्र किमपि पठामः ऊपर से पढ़ते हैं किन्तु यदि रोगस्य औषधम् इदमेव इति यदि वयं स्वीकुर्मः तर्हि तत्र दुष्परिणामः भवति खलु अस्माकं कृते तथैव यदि कश्चन तज्ञः अस्ति एतदौषधम् एतस्य रोगस्य समीचीनम् इति यदि कश्चन वदति तर्हि तथा स्वीकरणं सम्यक् भवति शास्त्राणां वचनानि तथैव भवन्ति औषधालयम् इति भवति गुरुं विहाय कश्चन ज्ञानी विज्ञानी यदि नास्ति तर्हि शास्त्रवचनं कथं कुत्र कथं प्रयोगः करणीयः इत्यादि न ज्ञायते
तर्हि तदर्थं केवलं पठनम् एवम् अस्ति। तत्र किमर्थम् एवं लिखितमस्ति इत्यादि अस्माभिः अवलोकनीयम्। यथा किमपि दोषः मत्पक्षतः वक्तुं शक्नोमि, अतः अहम् एतद् उक्तवान्। नाप्सु रेतः समुत्सृजेत् इति अस्ति। पुनः इति कौर्मे कौर्मे उपविभागे, कूर्म पुराण के उपविभाग में ऐसा कुछ है। पारदम, रेतः इत्युक्ते पारदम इत्यपि अस्ति। पारद को भी रेत, रेतः इति नाम अस्ति। जलम इति निघण्टुः। वृंष्टि लक्षणानाम् अपां देवानां, वृंष्टि लक्षणानाम् अपां देवानां रेतस्तु आद्रेत उच्यते। तथा चोपनिषत् देवानां रेतो वर्षमिति, देवानां रेतो वर्षमिति। वो देवताओं का रेतस, वृष्टि ही देवताओं का रेता है, एवं इति एवं अस्ति। अथवा अहम् अन्यथा अर्थं गृह्णामि। इति तट्टीकायां देवराज यज्वा यथा ऋग्वेदे अस्मे रेतः सिञ्चन्तं यन्मनुर्हितम्, अस्मे रेतः सिञ्चन्तं यन्मनुर्हितम् इत्येवम् अस्ति। तर्हि रेतस् इति रेतस् इति नपुंसकलिङ्गस्य शब्दः अस्ति। तत्र समानार्थकशब्दाः एवं सन्ति। उसके समानार्थक शब्द शुक्र, तेजस्, रेतस्, बीज, वीर्य, इन्द्रिय इत्येवं तत्र समानार्थकपदानि सन्ति। तर्हि एतत् किमर्थं चर्च्यमाणमस्ति? विश्वरेताः इति विष्णोः एकं नाम। विश्वरेताः, विश्वरेताः ऐसा विष्णु का नाम है। तर्हि रेतस्य शब्द का अर्थ हम देख रहे थे। तर्हि रेतस्य द सेमिनल फ्लूइड क्विक सिल्वर इत्यपि अस्ति असुन्। पुनः किम् अस्ति? सीमन विरैल सीड इति अस्ति। अफ्लो करेंट इत्यपि अस्ति। रेतस् इत्युक्ते अफ्लो इत्यपि अस्ति। प्रोगेन प्रोगेनी ऑफ स्प्रिंग इति किमपि अस्ति। पुनः क्विक सिल्वर इत्यपि अस्ति। पुनः सिन, मोस्टली इन द लास्ट सीन्स, सिन् इति SIN इति अपि अस्ति। अहं न जानामि अर्थं। रेतधाः पुत्रो, रेतधाः पुत्रो नयति नरदेव यमक्षयात्। द सेमिनल डक्ट और कैनल एवं सर्वम् अस्ति। अस्तु, रेतस् इत्युक्ते तत्र बहुविध अर्थाः अपि सन्ति। वाटर् इत्यपि अर्थः अस्ति। क्विक सिल्वर, सिन्, पुनः ऑफ स्प्रिंग, फ्लो ऑफ सीमन, फ्लो इत्यपि अस्ति। स्ट्रीम, करेंट, फ्लो ऑफ रेन और वाटर इत्यपि अस्ति। तर्हि रेतस् शब्दस्य एवमेवं प्रयोगः तत्र श्रूयते। ऐसे ऐसे प्रयोग सुनाई दे रहा है। तर्हि तत्र अविभक्तं विभक्तेषु यज्ञानं विद्धि सात्विकम् इति रीत्या, जो विभक्त विषयों में जो अविभक्त विषय होता है, इत्युक्ते वैरायटी वैरायटी चीजों में जो कॉमन फैक्टर होता है वही फैक्ट, तदेव सत्यं भवति इति, तदेव सात्विकं ज्ञानं भवति इति उक्तरीत्या विविधेषु स्थानेषु रेतस् इति शब्दस्य प्रयोगः अस्ति। तत्र सर्वत्र यत् समानधर्म यस्य वर्तते तस्यापि ज्ञानम् अस्माभिः प्राप्तव्यमस्ति। तर्हि किमस्ति? विश्वरेताः इत्युक्ते तर्हि विश्वेन सह रेतस् शब्दः युज्यते चेत्, विश्व के साथ रेतस् शब्द जुड़ गया तो क्या अर्थ बनेगा? किमर्थं भवति? कः अर्थः भवति इति पश्यामः। विश्वस्य कारणत्वात् विश्वरेताः इति। विश्व के, विश्वस्य रेताः, विश्व के कारण होने के कारण
उ विश्वरेताः इति। तर्हि विश्वरेताः इति एवम् अस्ति। तर्हि विश्व विश्वम इति पूर्वमेव आगतम। हाँ, विष्णु का पहला नाम इसमें विष्णु सहस्र नाम में क्या था? विश्वम विष्णुर्वषट्कारो इति। विश्वम स्वयमेव विश्वम अस्ति इति अनादि। पुनः विश्व शब्दस्य अर्थः किम् आसीत्? विश्व शब्दस्य अर्थः विशति इति। एकं क्षणं, मम पुरतः गावः आगताः, अतः ध्यानं तत्र गतं। पुरतः एव अत्रैव आगताः गावः। दृश्यते खलु? आ? साक्षात् पुरतः समागताः किल? ध्यानं तत्र गतं। किमपि न कुर्वन्ति गावः। तर्हि विश्वमस्ति, अहमपि विश्वे अस्मि खलु। विश्वे एतत् सर्वमस्ति। विश्वदर्शनं निरन्तरं भवति। अधुना गावः दृश्यन्ते, किञ्चित् क्षणात् पूर्वं पुस्तकं दृश्यते, ततः पूर्वं किमपि अन्यत् दृश्यते। एवम् अनन्त कोटिब्रह्माण्डम् इत्यपि वदन्ति खलु। तर्हि तादृशं तत्र अनन्तं पुनः ब्रह्म बृहत् अस्ति। तादृशं तत्र विश्वम् इति स्वयमेव विष्णुः एव विश्वम् इति अस्ति। अथवा यत्र अस्माकं प्रवेशः भवति तद् विश्वं, जहाँ सब कुछ प्रविष्ट है, जिसमें सब कुछ अंतर्निहित है, वही विश्व। यत्र सर्वं विष्टम अस्ति तद् विश्वम, जहाँ सब कुछ प्रविष्ट है उसी को विश्व कहा जाता है। तर्हि तादृशः परमात्मनि एव सर्वं प्रविष्टमस्ति। परमात्मा में ही सब कुछ प्रविष्ट है। तर्हि परमात्मा एव विश्वम् इति अस्ति। किन्तु विश्वम् इति तत्र एवमपि यदा पश्यामः, तर्हि विश्वस्य कारणं किम् इत्यपि प्रश्नः भवति चेत् विश्वस्य कारणमपि स एव इति। विश्वमपि स एव, विश्वरेताः अपि स एव, विश्वकारणम् इत्यपि अत्र हम्म, स्वीकर्तुं शक्यते। एतावत् मनसि आगतं। तर्हि अग्रे गच्छामः। भवतां मनसि किमपि आगच्छति वा विश्वरेताः इति शब्दस्य उपरि? हम्म, चिन्तनं किमपि अस्ति वा? विश्वकारणं, तर्हि विश्वस्य कारणम् एकं वा बहु वा? विश्व के कारण एक होता है या बहुत होते हैं? अथवा विश्वस्य किमपि कारणमेव नास्ति इति अस्ति वा? विश्व का कोई भी कारण नहीं है। यथा एवमपि वक्तुं शक्यते वा? हम्म? तर्हि विश्वं किम् इति पुनः एकवारं पश्यामः। विश्वं नाम किम् अस्ति? विश्वम् इति एकं ज्ञानमस्ति वा, अथवा स्थूलरूपेण यथा किमपि अन्यत् पदार्थः किमपि जगति अस्ति इति, इत्युक्ते किमपि अस्ति इति पदार्थः वा, अथवा ज्ञानं वा? अथवा वयं सर्वम् अस्ति अस्ति इति प्रयोगं कुर्मः, है एवं प्रयोग करते हैं। यथा उदाहरणार्थं सूर्यः अस्ति, गृहम् अस्ति, वृक्षः अस्ति, गावः सन्ति, दूरवाणी अस्ति, मम मुखम् अस्ति, शब्दः अस्ति, सर्वत्र अस्ति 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 इति प्रयोगं कुर्मः खलु। अत्र किम् अस्ति? ज्ञानम् अस्ति वा, अथवा किञ्चित् तदेव पदार्थः अस्ति वा? अहं वक्तुं न शक्नोमि किं वक्तव्यं मनसि अस्ति इति। अवगतं वा? सूर्यः अस्ति इति वयं प्रयोगं कुर्मः। सूर्यः अस्ति इत्युक्ते सूर्यस्य ज्ञानं अस्ति इति खलु। सूर्यस्य अस्तित्वज्ञानम् अस्ति इति वा? कथं वक्तव्यं? अ, सु- तत्र ज्ञानमेव प्रधानमस्ति खलु। ज्ञान ही प्रधानः। सूर्यः अस्ति इत्युक्ते सूर्यस्य ज्ञानम् अस्ति इति अपि अर्थः। तर्हि किं निष्पन्नमस्ति एतेन? क्या निष्पन्न हुआ?
अ, तर्हि ज्ञानम कार्यमस्ति। जब सूर्य है ऐसा ज्ञान हो रहा है, ये कार्य है, एतत् कार्यमस्ति। तर्हि एतस्य कारणं किमस्ति? मूलं कारणं तर्हि विष्णुः इति। तत्र स्थूलरूपेण वदामि, अन्तः न प्रविष्टः अस्मि। बहु निगूढम् अस्ति, गुह्यम् अस्ति इति वदन्ति एतत् सर्वम्। अतः तथा प्रभावकरं नास्ति मम एतत् वचनं वा भवतु, अथवा ज्ञानप्रदम् इति पूर्णतया नास्ति। यदि सम्यक् ज्ञानं भवति अन्तः, वस्तुतः प्रवेशः यदि भवति, तर्हि सम्यक्तया विश्वरेताः, विश्वकारणं किम् अस्ति इति ज्ञायते। अस्तु, कोऽपि एवं पदार्थः अस्ति वा यत् कारणं विना अस्ति इति, अकारणम् इति? जिस पदार्थ का कोई कारण नहीं है, ऐसा कोई पदार्थ है? आकाशस्य कारणं किम् अस्ति इति चिन्तयामः चेत्, आकाशः इति किमस्ति? एकं ज्ञानमस्ति, एक ज्ञान है आकाश। आकाश का ज्ञान हो रहा है, यथा अनुमानेन ज्ञायते। अहं हस्तम् उपरि नयामि, अत्र किमपि कस्यापि किं नास्ति, किं किं वदन्ति, प्रतिरोधः नास्ति, किसी का प्रतिरोध नहीं है, इसीलिए मैं ऊपर उठा रहा हूँ हाथ को। तर्हि आकाशः अस्ति इति अत्र अहं वदामि। अ, अ, तर्हि एतत् ज्ञानं, आकाशः इति किमस्ति? ज्ञानमस्ति वा, अथवा वस्तुतः किमपि पदार्थः अस्ति वा इति चिन्तयामः चेत्, मूलतया ज्ञानमेव अस्ति खलु। पदार्थः इति अन्यत् भवतु, तत्र ज्ञानमेव पदार्थः अस्ति। ज्ञान ही वो पदार्थ बना है। अहम मम मनसः चिन्तनानुगुणं वदन् अस्मि, मन के चिन्तनानुसार बोल रहा हूँ। भवतां कृते किमपि एवं चिन्तनं सम्यक् भासते वा, अथवा ज्ञायते वा किं चिन्तयन् अस्मि इति? कुछ आप सोच पा रहा है क्या? क्या चिंतन? वर्षा भगिनी, दीपशिखा भगिनी, पुनः अन्ये वदन्तु। हम्म, अ, किमपि प्रतिक्रियां प्रयच्छन्तु। आम्, आम्, अ, ज्ञाय विश्वं वयं किं सर्वस् सर्वम् एवम् अर्थमस्ति खलु विश्वं सर्वं। तदेव अहं पश्यन् अस्मि अधुना। विश्वरेताः इति शब्दः आगतः, विश्वस्य कारणम् इति। केवलं शब्दकथनेन किं विश्वस्य कारणं, विश्वकारणं, विश्वरेताः विष्णुः इति कथितमस्ति, किन्तु एतत् टेप् रिकार्डर् सदृशम् आसीत् जातं खलु। यथा विश्वरेताः, विश्व के कारण कह दिए, तर्हि विश्वकारणम् इत्यस्य कः अर्थः? एतत् तु मनसि न स्फुटं न भवेत्, न जातमस्ति। कथं भवति तत्तु इति? तर्हि कारणं विश्वस्य किं भवति इति भवन्तः वदन्तु। एतत् महद्विश्वमस्ति, विश्वस्य कारणं किमपि भवति वा इति द्रष्टुं विश्वं नाम किम् अस्ति इति आदौ चिन्तनीयं भवति। तर्हि विश्व का कारण, विश्व सर्वदा अस्ति, तर्हि तस्य कारणं कथं भवति इत्यपि प्रश्नः भवितुमर्हति। ऐसे भी प्रश्न बन सकता है। विश्व तो हर समय है, यथा विश्वम इति विष्णोः एव नाम, विष्णु का ही नाम है, हर समय है। कदापि तस्य विनाशः नास्ति, उत्पत्तिः नास्ति। तर्हि एतस्य कारणं किमपि वक्तुं शक्यते वा इति प्रश्नः भवति। अ, न- तर्हि किम् उत्तरम् अस्य? तर्हि तर्हि मया तत्र चिन्त्यते, तत्र विश्वम् इति ज्ञानमस्ति वा, कश्चन उत्पद्यमानः वा भवतु, अनुत्पद्यमानः वा भवतु, किमपि पदार्थलक्षणं किमपि भवतु, अ, अनादि अनन्त अस्ति, आकाशः अनादि अनन्तमस्ति, इत्येवमेव चिन्तयामः। किन्तु आकाश इति किमस्ति?
ज्ञानम् अस्ति वा अथवा आकाशः इति ज्ञान भिन्नं किमपि अस्ति वा? ज्ञान से भिन्न कुछ है क्या, या ज्ञान ही आकाश है? भवतां चिन्तनं किमस्ति? ज्ञानमेव आकाशं वा, अथवा आकाशज्ञानभिन्नं किमपि अस्ति वा आकाशः? एवं प्रश्नं किञ्चित् विचित्रं भासते वा? द्वयोपि अस्ति इति मन्ये। हा? द्वयोपि अस्ति इति मन्ये। इत्युक्ते आकाशज्ञानं भिन्नम्, आकाशः भिन्नः इति वा? द्वयोपि ज्ञानमपि अस्ति। अन्य किम् उक्तवान् भवान्? आकाश इत्युक्ते यथा अधुना मम पुरतः वृक्षः अस्ति, आम् वृक्षः अस्ति इति अस्ति, अत्र वृक्षः अस्ति पुरतः। आम् तर्हि वृक्षज्ञानम् इति भिन्नं, वृक्षः भिन्नः इति अस्ति वा, अथवा द्वयमपि एकमेव? द्वयमपि एकमेव इति मन्ये। अहं तु इत्युक्ते अस्माकं बुद्धिः तत्र नास्ति, किन्तु सर्वं संविद्मयम् इति वदन्ति। सब कुछ संवित् इत्युक्ते ज्ञानमेव इति। संवित् इत्युक्ते ज्ञानं, विद्या इत्युक्ते तदपि ज्ञानं, विद्यते इति विद्या, जो है उसी को विद्या कहते हैं। तर्हि ज्ञानमेव अस्ति। अधुना जगदस्ति इत्युक्ते किमस्ति? जगत् ज्ञानमस्ति इति, जगत् का ज्ञान है इत्येव अर्थः। सूर्यः अस्ति इत्यत्र कः अर्थः? सूर्यज्ञानमस्ति इत्युक्ते ज्ञानस्वरूपमस्ति सर्वम् इति। तर्हि ज्ञानम् इत्युक्ते किम् इति इतोपि प्रश्नः भवति। अतः तत्र व्याकरणशास्त्रे उक्तमेव अस्ति, एकः शब्दः सम्यक् ज्ञातः सुष्ठु प्रयुक्तः सः स्वर्गे लोके कामधुग् भवति इति। एक शब्द को अच्छे तरीके से जान लिया और अच्छे तरीके से प्रयोग कर लिया तो वो स्वर्ग लोक में कामधुग् जो चाहता है वो पा सकता है, वैसा स्थिति उसका बन सकता है। तर्हि तादृशम् एकशब्दज्ञानम् अस्माकं कियत् कष्टं भवति इति। तर्हि विश्वम् इति ज्ञानम् इति स्वीकुर्मः चेत् तत् ज्ञानं परिवर्त्यमानम् अस्ति वा अथवा एकविधम् अस्ति वा इति पश्यामः चेत् किञ्चित् परिवर्तमानम् अस्ति खलु विश्वम् इति। प्रतिक्षणं परिवर्तते। अधुना एकं पश्यामि, किञ्चित् कालानन्तरम् अन्यत् पश्यामि, इत्युक्ते परिवर्तनम् एव दृश्यते इति एकं। किन्तु दृश्यरूपेण एकमेव अस्ति। मतलब ये दृष्टा, अहं दृष्टा एतत् दृश्यम् इति। ह्यः अपि एतत् विश्वं दृश्यमेव, कल भी ये दृश्य ही था, आज भी ये दृश्य ही है, सो श्वः अपि दृश्यमेव भवति इति। इत्युक्ते देखने योग्य इति समानमस्ति, किञ्चित् भिन्नमपि अस्ति। तर्हि यत् परिवर्तनं जायते इति यदि स्वीकुर्मः, विश्व परिवर्तन हो रहा है। यदि विश्वं कांस्टेंट इति स्वीकुर्मः चेत् विष्णुः इत्येव। विश्वं वेरिएबल इति स्वीकुर्मः चेत् वेरी हो रहा है, विश्व चेंज हो रहा है, एवं स्वीकुर्मः चेत् तत्र चेंज किमर्थं भवति, वेरी क्यों हो रहा है? विश्वः नित्यपरिवर्तनं किमर्थम् अस्ति इत्युक्ते नित्यपरिवर्तनं तस्यापि किमपि कारणमस्ति, उसका भी कुछ कारण है। तर्हि तत् यत्किमपि अस्ति कारणं, तर्हि जो कुछ भी कारण है, श्रीमद्भगवद्गीता मध्ये इदानीं मम समीपे पुस्तकं नास्ति, किन्तु अस्ति खलु, न रूपं स्येह तत्त्वोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असंगशस्त्रेण दृढ़ेन चित्वा। इत्युक्ते असंग शस्त्र से इस महान वृक्ष को छेद करना चाहिए, संसार वृक्ष को इति। रूपं स्येह तत्त्वोपलभ्यते, तस्य रूपं तु स्थिरं नास्ति। आम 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 आम, नान्तो न चादिर न च संप्रतिष्ठा, कोई प्रतिष्ठा भी नहीं है इस विश्व का। तर्हि तादृशं किमर्थमस्ति, किमपि अत्र किं कारणम् इत्युक्ते विश्वरेताः, विश्वकारणम् एषः एव।
कः? महाविष्णुः। तर्हि विश्वरेताः इति तत्र स्वीकृतम्। पुनः रेतस् इति धातोः विषये अपि अस्माभिः किञ्चित् चर्चितं। पुनः प्रजाभवः इति अग्रे। सर्वाः प्रजाः यत्सकाशात् उद्भवन्ति स प्रजाभवः। जिसके पास सारे प्रजा उद्भव होते हैं। तर्हि सर्व सर्व प्रजाः यत् सकाशात् जिसके पास जिससे यत् सकाशात् इत्युक्ते जिससे पंचमी विभक्ति इति स्वीकर्तुं शक्यते। जिससे उत्पन्न होते हैं सारे प्रजा। प्रजा इति शब्दस्य कः अर्थः? प्रकृष्टेन जायते इति वा? प्रजाः प्रजा विश्वरेता प्रजाभवः। अग्रिमं नाम अहः इति। प्रजा सन्ततिः सन्ततिः इति अस्ति। सम्यक् तनोति। जो मूल ऋषि धर्मम् अस्ति तत् संततिः सम्यक रूपेण तनोति। ले जाना, अच्छे तरीके से ले जाना। जो मूल ऋषि धर्म ज्ञानम यदस्ति मनुष्यों में, जो ऋषि धर्म है, जो गोत्र धर्म है, विश्वामित्र गोत्रम अथवा अन्य अन्य गोत्राणि भवन्ति, तद्धर्मम् अग्रे यथावत् नयन्ति, यथावत् नयति इति संततिः। अच्छा तन करने वाला, अच्छा ले जाने वाला एवं। इश्वा छल्ली, प्रसूतिः, विसृष्टिः, स्यूतिः, सूतिः इत्येवम् अस्ति। प्रजा नाम सन्ततिः, सन्तनः, सन्तानः इत्येवम् अस्ति। सम्यक् तानः, सन्तानः इति। मलयाळं सन्तति, आङ्ग्लं चैल्ड, हिंदी संतति, संतति, संतान। प्रजा प्रजायते इति प्रजाः, प्रजायते उत्पन्न होते हैं, इसीलिए प्रजा। उपसर्गे संततिः। पितृमातृगुणदोषेण प्रजा विभिन्ना भवति। पितृमात्रा माता पितरों के गुण और दोषों से प्रजा अलग अलग होते हैं, भवन्ति भवति। यथा अग्निपुराणे मातॄणां शीलदोषेण पितृशील गुणेन च विभिन्नास्तु प्रजा सर्वाः भवन्ति भवशीलिनाम् इति अस्ति। मातॄणां शीलदोषेण, शील के कारण, पितृशील गुणेन च, पितृ के शील गुण के कारण, विभिन्नास्तु प्रजा सर्वाः भवन्ति भवशीलिनां जनः इत्यमरः। प्रजानां विनयाघानां रक्षणात् भरणादपि सपिता पितरस्तासां केवलं जन्महेतवः। प्रजानां विनयाघानां रक्षणात् भरणादपि सपिता पितरस्तासां केवलं जन्महेतवः। किमपि अस्ति, उत्पत्तिः इत्यपि अस्ति। पुनः प्रजायै मृत्येव त्वत् पुनः मार्ताण्ड महाभरत इति वेदवाक्यम् अस्ति। अस्तु, एवं प्रजाभवः। प्रजा इत्युक्ते पीपल इति, अथवा यत् प्रजायते इति प्रजाः, जो प्रजायते प्रजाः इत्येवम् अर्थः अस्ति। तर्हि तस्य प्रजा प्रजाभवः। तर्हि उद्भवः। एवं भवः इति अन्ते भवेत् तादृशशब्दान् वदन्ति वा? यथा उद्भवः, उपरि भवति इति उद्भवः। एवम् अन्ये अन्ये शब्दाः सन्ति वा? प्रजाभवः, मरुद्भवः, अथवा अन्यत् अन्य शब्दं स्मरन्ति वा? आशीर्वाद क्या? आशीर्वाद समय एवं भवति खलु। आयुष्मान् भवः। भव इति केवलं भव इति अस्ति, तत्र भव लोट् लकारः। त्वं भव, तुम
बनो ऐसा अर्थ में है। भवः इत्युक्ते होने वाला व्यक्ति एवं भवः। प्रजाभवः, भवः, संभवः, संभवः इति अस्ति। तर्हि तादृशमेव शब्दः अत्रापि प्रजाभवः। इत्युक्ते तस्य कारणम् इत्यपि अस्ति, अथवा एतस्मादेव भवति, यहाँ से ही प्रजा उत्पन्न होते हैं इत्युक्ते तत्र मूलं मेटीरियल् अपि तदेव अस्ति इति। एको विष्णुः महद्भूतं पृथग्भूतान्यनेकशः इत्येवम् आगच्छति। एक ही विष्णु महद्भूतं पृथग्भूतानि अनेकशः, एक ही विष्णु महान स्वरूप का जो है वो पृथक भूतानि अलग अलग रूप में वो हो गया है, अनेकशः अनेक प्रकार से। त्रीन लोकान व्याप्य भूतात्मा, तीनों लोक व्याप्त करके भूतात्मा भुंगते विश्वभुक अव्ययः, भुंगते वो भोग करता है, तीनों लोकों में व्याप्त होकर अलग अलग स्वरूपों में वो सब कुछ भोग करता है। सर्व भुक भवति इति। भुंगते विश्वभुक अव्ययः, अव्ययः वो अव्यय है। एवं तत्र विष्णोः विषये उच्यते। तर्हि प्रजाभवः इत्युक्ते सर्वं तस्मादेव भवति, वहां से ही होता है, वही सब कुछ होता है। स एव सर्वं भवति, स एव भवः। पूर्वम् आगतं खलु भवः, कुत्र कस्मिन् श्लोके अस्ति? आरम्भे एव नाम आसीत्। भूतभव्य भवत्प्रभुः, भूतकृत् भूतभृद्भावो भूतात्मा भूतभावनः, भूतात्मा परमात्मा च मुक्तानां परमा गतिः, अव्ययः पुरुषः साक्षी। एवमेव तत्र भवन् बहूनि तत्र सन्ति। भावनो भर्ता प्रभवः, प्रभवः इति पूर्वम् आगतं। प्रभवः ऐसा नाम आया था। प्रभव होना, प्रभवः इत्युक्ते उत्पत्तिः, प्रलयः इत्युक्ते न विनाशः अस्ति। तर्हि भवनं होना, रहना, प्रजा यही होता है इत्युक्ते प्रजाभवः इति, अथवा एतस्मादेव प्रजाः भवन्ति इति, प्रजाभवः। अस्तु, भवतु। विश्वरेताः प्रजाभवः इति विषये एतावत् सर्वं चर्चितं, किन्तु परमात्मज्ञानं वयं बहूनि नामानि पठन्तः स्मः, किन्तु परमात्मज्ञानम् इति यद्भवति तत्तु अखण्डं ज्ञानम् इति वदन्ति। अखण्ड ज्ञान ऐसा कहते हैं। इत्युक्ते तत्र खण्डनं मध्ये खण्डनं नास्ति। खण्डनम् इत्युक्ते बीच में कोई ज्ञान इतना देर तक हुआ, कुछ पञ्चनिमेषार्थं ज्ञानं नाभूत् इति चिन्तयन्तु। पञ्चनिमेषं भगवत् साक्षात्कारः जातः, पञ्चनिमेषं किमपि ज्ञानं नाभूत्, अनन्तरं पुनः पञ्चनिमेषात् पुनः आरभ्यते इति नास्ति तत्तु। इत्युक्ते अखण्डमस्ति इति। अखण्डं ज्ञानं निरन्तरं भगवद्विज्ञानं तत्र भवति। इत्युक्ते कथं वक्तव्यं, तस्य स्वरूपम् एव अखण्डमस्ति चेत् अखंडत्वेन ज्ञानम भवितुम, हम खुद अखंड बनेंगे तो अखंड का ज्ञान कर सकते हैं। स्वयमेव अनन्ताः भवामः चेत् अनन्तस्य ज्ञानं कर्तुं शक्यते। अहमेव अल्पायुष्कः अस्मि, केवलं दिनद्वयं मम जीवनमस्ति, दिनद्वयम् अहं तिष्ठामि, तर्हि कथं भवति ज्ञानम् इति प्रश्नः भवति। दिनद्वयमेव अहं तिष्ठामि, किन्तु अखण्डस्य ज्ञानं कर्तव्यम् इति चेत् कथम्? अथवा अहम केवलम 2 सेंटीमीटर जगह में खड़ा हूँ, अथवा 1 मीटर जगह में खड़ा हूँ, ब्रह्म तत्र परमात्मा तु अनन्तः अस्ति, तर्हि अनन्तस्य ज्ञानं 2 मीटर जगह से कैसे कर सकते हैं? अनन्तस्य ज्ञानं कर्तुम् अनन्तत्वं यदि अत्र अस्ति, अनंत दर्शन सामर्थ्यम यदि एतयोः नेत्रयोः यदि अस्ति, इन दोनों नेत्रों का अनंत को देखने का सामर्थ्य हो, तो
अनन्तं द्रष्टुं शक्यते। तर्हि अनन्तं द्रष्टुम् अनन्तसामर्थ्यम् अस्माकमपि अपेक्षते खलु। तर्हि तादृशं नास्ति, अस्माकं तु अन्तम् अस्ति एकस्य सामर्थ्यस्य, कुछ हद है तत्र किमपि एंड पॉइंट इति किमपि अस्ति अस्माकं ज्ञानस्य अथवा अस्माकं चिन्तनशैलेः। या हम ही ऐसे जीवन बना दिए हैं, हम इतना ही चिंतन कर सकते हैं इत्युक्ते वयं परमात्मनः विषये अपि कथं चिन्तयामः, एक लिमिट में चिंतन करते हैं हम। ओ परमात्मा इत्युक्ते एतावत् भवितुम् अर्हति इति उतने ही लिमिट में रहते हैं। तर्हि ये यथा मां प्रपद्यन्ते तां तथैव भजाम्यहम् इति रीत्या सः भवति। तर्हि एवं मनसि आगतं वदामि। गुणदोषाः भवन्ति, पुनः तथा ज्ञानं सम्यक् ज्ञानं नास्ति। अस्तु, पश्यन्तु मम पुरतः गौः समागतः अस्ति। समागत्य तिष्ठति एवमेव। दृश्यते वा? बहु सम्यक् आं दृश्यते। गृहस्य पुरतः अस्मि, मम गृहस्य पुरतः उपविशामि। एवं बहवः सन्ति गावः, किन्तु अन्यत्र सन्ति। इतोपि एकः आगतः गौः। वस्तुतः ज्ञानी नास्मि, किमपि वदामि सर्वं शृण्वन्ति। किमपि चिन्तनं किञ्चित् कालं भवति। मम एकं दिनं वदामि। एका घटना किञ्चित् दिनात् पूर्वं संवृत्ता। घटना इत्युक्ते एकं क्षणं मम जीवने तत् वक्तव्यमस्ति। यथा वदामि चेत् मह्यमपि किञ्चित् समाधानमपि भवति, आनन्दः अपि वर्धते। किमर्थम् इत्युक्ते एतदेव तत्र आध्यात्मिकविषये अथवा ज्ञानस्य विषये एव किमपि एकं स्टेप् अस्ति। एकं स्टेप् इत्युक्ते उपरि गतवान् इति न, किन्तु एक घटना ऐसा हुआ ऐसे विषयों के ऊपर। एकत्र एकस्यां संस्थां गतवान्। एक संस्था आध्यात्मिक संस्था इति बहवः सन्ति। अस्माकं किं विश्वे बहुविधचिन्तनानि सन्ति। सब लोग परमात्मा को स्वयं स्वयं व्याख्या करते हैं। सर्वेपि वदन्ति स्वयमेव अनुभविनः एतदेव परम सत्यम इति सर्वेपि वदन्ति। सब लोग बोलते रहते हैं वही परम सत्य है। एवं इत्युक्ते सत्यं भिन्नं भिन्नं वदन्ति सर्वेपि। सब लोग अलग अलग सत्य कहते रहते हैं, किंतु सब लोग कहते हैं स्वयं का ही ज्ञान सत्य है। एवं एवं भवति खलु। तादृशे सन्दर्भः आसीत्। किन्तु मया तत्र विरोधमपि न कर्तव्यं कस्यापि। इत्युक्ते इतना वैरायटी होने के बावजूद भी हम प्यार से रह सकते हैं, प्रीत्या भवितुं शक्नुमः। तथापि मम किमपि एतादृशविषये किमपि घटना अस्ति, अहं वदामि। कदापि स्मारयन्तु, तदा वदामि किं जातम् इति। अधुना समयः जातः, अतः अत्रैव विरमामि। अस्तु वा? धन्यवादः महोदय। अस्तु अस्तु, समापयामि। श्रीकृष्णार्पणमस्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। श्रीकृष्णार्पणमस्तु। धन्यवादः।